येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दपारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनामपारायणादिषु विप्रकीर्णस्थितं तस्य क्रियते सारसङ्ग्रहः। इष्टुपसङ्ख्यानवती शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते यस्य ग्रन्थकारेण। अव्ययसंज्ञा प्रकरणम् इदानीं प्रारब्धं वर्तते। स्वरादिनिपातमव्ययम् इति सूत्रम् अव्ययसंज्ञायाः विधायकम्। तस्य अनन्तरम् इदं सूत्रं वर्तते तद्धितश्च असर्वविभक्तिः इति। किम् अनुवर्तते? अव्ययम् इति अनुवर्तते। तद्धितः असर्वविभक्तिः अव्ययम् इति अव्ययम् इति अनुवर्तते। अत्र किम् उद्दिश्य अत्र अव्ययसंज्ञा विधीयते? कस्य इदानीम् अव्ययसंज्ञा भवति? तद्धितान्तशब्दानां। तद्धितस्य। तद्धितः असर्वविभक्तिः इति प्रथमान्तशब्दः तावत् तद्धितः इत्यपि वर्तते, असर्वविभक्तिः इत्यपि वर्तते। तत्र असर्वविभक्तिः इति तस्य विशेषणं, तद्धितः इति विशेष्यं खलु। असर्वविभक्तिः इति तद्धितशब्दस्य विशेषणं। तद्धितः इति शब्दस्तावत् विशेष्यम्। एवं च असर्वविभक्तिः तद्धितः अव्ययं भवति इति सूत्रार्थः भवति खलु। असर्वविभक्तिः तद्धितः अव्ययम् भवति अथवा अस्ति वाक्याध्याहारः। वृत्तिं पश्यामः। तद्धितान्तशब्दः असर्वविभक्तिः अव्ययसंज्ञो भवति। तद्धितान्तः शब्दः असर्वविभक्तिः अव्ययसंज्ञो भवति इति वृत्तिः। यः शब्दः तद्धितान्तः भवति सः कीदृशः स्यात्? असर्वविभक्तिः स्यात्। सः किं भवति? अव्ययसंज्ञो भवति इति। एवं वा? सूत्रार्थः अवगतो वा? अवगतम्। इदानीं प्रश्नः आयाति। तत्र तद्धितान्तः इति शब्दः खलु। तद्धितान्तशब्दः असर्वविभक्तिः किं भवति? अव्ययसंज्ञो भवति इति सूत्रार्थः वर्णितः वृत्तिकारेण। तत्र तद्धितान्तः इत्यत्र कश्चन आक्षेपः वर्तते अस्माकं। किमर्थं तद्धितान्तः इति? कुतो न तद्धितः इत्येव? तद्धितः इति प्रत्ययः खलु। तद्धितः इति कस्य नाम? प्रत्ययसमूहस्य खलु नाम तद्धितः इति। प्रत्ययस्य तद्धितः इति नाम। प्रत्ययग्रहणं कृतम्। अव्ययम् इति संज्ञाविधिः विधीयते अत्र सूत्रे। तद्धितः इति प्रत्ययस्य ग्रहणं करोति, अव्ययसंज्ञा च विधीयते। इदानीं संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्नास्ति इति परिभाषा अस्माभिः पठिता पूर्वं। यदा संज्ञा विधीयते तत्र यदि प्रत्ययग्रहणं कुर्वन्ति तर्हि तत्र तदन्तविधिर्न भवति इति सूत्रार्थ एका परिभाषा अस्माभिः पूर्वं पठिता वर्तते। तक्तवतो निष्ठा इत्यत्र
निष्ठासंज्ञा क्त प्रत्ययान्तस्य भवति वा केवलस्य क्त इति प्रत्ययस्य भवति वा? केवलं त इति प्रत्ययस्य खलु प्रत्ययान्तस्य निष्ठासंज्ञा नास्ति, प्रत्ययान्तस्य तव तु प्रत्ययान्तस्य निष्ठासंज्ञा नास्ति, केवलस्य प्रत्ययस्य एव संज्ञा सा विधीयते। कुतः एवम्? इयं परिभाषा आसीत् तत्र संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिः नास्ति इति। तक्तवतो निष्ठा इत्यत्र अयं नियमः सङ्घटते स्म खलु। संज्ञाविधिः अस्ति, निष्ठा इति संज्ञा विधीयते, प्रत्ययस्य ग्रहणं कृतं तक्तवतु इति, तत्र तदन्तविधिः निषिध्यते। तेन क्तवतु प्रत्ययौ निष्ठासंज्ञौ भवतः इति सूत्रार्थः वर्णितः। अत्र किमर्थं तस्य विपर्ययः क्रियते? तद्धितः असर्वविभक्तिः तद्धितः अव्ययसंज्ञको भवति, तद्धितान्तः इति कथं सूत्रार्थः वर्णितः इति चेत्, यद्यपि संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्नास्ति इति अस्ति परिभाषा, तथापि यदि अव्ययसंज्ञा केवलस्य तद्धितस्य क्रियते, तद्धितान्तस्य न क्रियते इति मन्यामहे, तर्हि किं प्रयोजनं स्यात्? अव्ययसंज्ञायाः प्रयोजनं किम्? अव्ययादाप्सुपः इत्यादि खलु। अव्ययात् उपः लुक् स्यात् इति बहूनि प्रयोजनानि सन्ति तस्य अव्ययसंज्ञायाः। परन्तु तत्र यदि केवलस्य तद्धितस्य केवलस्य यदि संज्ञा क्रियते तदा प्रयोजनं न भवति। तद्धितान्तस्य यदा संज्ञा क्रियते तदा एव किमपि प्रयोजनाय तिष्ठति। अतः केवलस्य प्रत्ययस्य संज्ञाकरणे प्रयोजनाभावात् तदन्तस्य नाम तद्धितान्तस्यैव संज्ञा भवति। अवगतं वा? अतः वृत्तौ किमुक्तं? तद्धितान्तः शब्दः असर्वविभक्तिः अव्ययसंज्ञं भवति, अव्ययसंज्ञो भवति इत्युक्तं खलु। एतत् किमर्थम् उक्तम् इति चेत्, इयं परिभाषा वर्तते संज्ञाविधौ प्रत्ययकरणे तदन्तविधिर्नास्ति इति, तथापि इयं परिभाषा विद्यते, तथापि यदि केवलस्य तद्धितस्य प्रत्ययसंज्ञा यदि अव्ययसंज्ञा यदा भवति तदा किमपि प्रयोजनं नास्ति अव्ययसंज्ञायाः। अतः पुनः वृत्तौ तद्धितशब्देन तद्धितान्तः इदानीम् असर्वविभक्तिः इति द्वितीयं पदं। तद्धितः असर्वविभक्तिः इति खलु सूत्रं। तद्धितः च असर्वविभक्तिः। असर्वविभक्तिः इत्यस्य कः अर्थः? यः कोऽपि वक्तुं पारयति वा? न सर्वविभक्तिः इति नैतत्पुरुष अस्ति अत्र। न सर्वविभक्तिः इत्यस्य को अर्थः स्यात्? नाम विभक्ति प्रत्ययः न आगच्छन्ति इति वा? नहीं है, जो सर्वविभक्त नहीं है, एवं खलु। यः असर्वविभक्तिः इत्यस्य कः अर्थः स्यात्? यदि केवलः नैतत्पुरुषसमासः स्यात् तर्हि कः अर्थः स्यात्? उत्तिति वा? उत्तिति भवति वा? सर्वविभक्ति सर्वविभक्तिः सर्वनामस्थाने सर्वविभक्तिः। असर्वविभक्तिः इत्युक्ते या काचित् विभक्तिः इत्यर्थः खलु। सर्वाविभक्तिः इति न, या काचित् विभक्तिः इत्यर्थः स्यात्। All vibhaktis, right? सर्वाविभक्ति। असर्वविभक्तिः विभक्तिः सर्वाचासो विभक्तिश्च इति सर्वविभक्तिः। तदनन्तरं न सर्वविभक्तिः असर्वविभक्तिः। यदि अयं समासः विप्रेतः तर्हि कः अर्थः स्यात् असर्वविभक्तिपदस्य? सर्वविभक्तिपदस्य अर्थः कः महोदय?
हा तदेव वर्ण्यते इदानीं यस्मात् न सर्वविभक्तेः उत्पत्तिः सः असर्वविभक्तिः यस्मात् न सर्वविभक्तेः उत्पत्तिर्भवति सः असर्वविभक्तिः इति भवति नोत्पद्यन्ते सर्वाविभक्तयः यस्मात् इति असर्वविभक्तिः बहुव्रीहिसमासः तत्पुरुषसमासः नास्ति बहुव्रीहिसमासः नोत्पद्यन्ते सर्वाविभक्तिः यस्मात् यस्मात् न सर्वविभक्तेः उत्पत्तिः सः असर्वविभक्तिः अवगतं वा नोत्पद्यन्ते यस्मात् न अवगतं महोदय हाँ न उत्पद्यन्ते सर्वा विभक्तयः यस्मात् यस्मात् शब्दात् यस्मात् तद्धितान्तात् सर्वा विभक्तिः न उत्पद्यते अव्ययः हाँ तदेव तादृशः तद्धितः अव्ययसंज्ञको भवति अत्र पश्यामः अत्र अवयवकार्त्स्नवृत्तिः सर्वशब्दः इति व्याख्यायते न्यासकारेण इदानीम् एकः शब्दः वर्तते उदाहरणार्थम् एकः एकः इति पदं वर्तते एकशब्दात् त्रयाणामपि वचनानाम् उत्पत्तिर्भवति वा एकः एकौ एके इति एवं भवति वा अथवा एकः एकम् एकेन केवलम् एकवचनं केवलम् एकवचनम् अत्र एकशब्दात् सर्वा विभक्तयः उत्पद्यन्ते वा न नोत्पद्यन्ते तर्हि अस्यापि अव्ययसंज्ञा वक्तुं शक्यते वा न शक्यते तद्धितान्तः नास्ति तद्धितान्तः नास्ति भवतु असर्वविभक्तिः इति वक्तुं शक्यते वा तस्य न विभक्तिः शक्यते सर्वा विभक्तिः यस्मात् वक्तुं शक्यते वा असर्वविभक्तिः शक्यते एकशब्दस्य वक्तुं शक्यते वा शक्यते शक्यते एवमेव द्विशब्दस्यापि वक्तुं शक्यते त्रिशब्दस्यापि वक्तुं शक्यते खलु द्विशब्दस्य अनन्तरं केवलं द्विवचनमेव भवति एकवचनं बहुवचनं तस्य न भवति तस्मात् न भवति खलु द्विशब्दात् एवं बहुशब्दादपि अथवा त्रिशब्दादपि केवलं बहुवचनस्य प्रयोगः भवति एकवचनं द्विवचनं च न भवतः इति न भवति असर्वविभक्तिः इति वक्तुं शक्यते परन्तु सः अर्थः अत्र अभिप्रेतः नास्ति इत्युक्ते असर्वविभक्तिः इत्यत्र एकशब्दात् यद्यपि एकशब्दः असर्वविभक्तिः इति विशेषणभाक् तथापि अत्र कः अर्थः अभिप्रेतः इति चेत् एका अपि विभक्तिः तस्मात् न उत्पद्येत ओके सर्व इत्युक्ते फुल्लि अवयवकार्त्स्न्यं कृत्स्नम् इत्यर्थः सर्वशब्दः कृत्स्नवृत्तौ वर्तते अवयवकार्त्स्नवृत्तिः सर्वशब्दः इत्युक्ते सर्वशब्दः असर्वविभक्तिः इत्यत्र सर्वशब्दः कस्मिन् अर्थे वर्तते बाहुल्यार्थे वर्तते इति न एकशब्दः उदाहरणार्थम् एकशब्दः असर्वविभक्तिः एकशब्दः इति वक्तुं शक्यते खलु उत्पद्यते सर्वाविभक्तिः मात् इति कृत्वा एकशब्दः असर्वविभक्तिः तत्र असर्वविभक्तिः इत्यत्र सर्वशब्दः तत्र उपयुज्यते तत्र सर्वशब्दस्य कः अर्थः अत्र प्रसज्य प्रतिषेधः वा न प्रसज्यप्रतिषेधः इति न तत्र पर्युदास एव पर्युदासम् आम् आम् तत्र न उत्पद्यते सर्वाविभक्तिः इत्यत्र अथवा प्रसज्यप्रतिषेधः इति वा मन्यन्तु चिन्ता नास्ति तत्र सर्वशब्दः कस्मिन् अर्थे वर्तते इति चेत् बाहुल्यार्थे वर्तते खलु न एकशब्दस्य असर्वविभक्तिः इति विशेषणं कस्मिन् अर्थे सर्वशब्दः यदा
बाहुल्यार्थे वर्तते तदा असर्वविभक्तिः। एकैकस्यापि अवयवस्य यदि वाचकः सर्वशब्दः भवति तदा एकशब्दस्य असर्वविभक्तिः इति विशेषणं न भवति। कुतः? तत्र एकवचनस्य उत्पत्तेः खलु। एकशब्दस्य असर्वविभक्तिः इति संज्ञा कस्मिन् अर्थे इति चेत् यदा सर्वशब्दः बाहुल्यवाची। बाहुल्यवाची इत्युक्ते बहु बहु many places it is not इत्यस्मिन् अर्थे बहु इत्यस्मिन् अर्थे यदा सर्वशब्दः तदा अस्मात् बहवः प्रत्ययाः नोत्पद्यन्ते खलु। द्विवचनसंज्ञकाः बहुवचनसंज्ञकाश्च प्रत्ययाः नोत्पद्यन्ते। अतः एकशब्दः असर्वविभक्तिः इति वक्तुं शक्यते। परन्तु यदि एकैकस्यापि अवयवस्य विवक्षा तदा भवति सर्वशब्दस्य, सर्वशब्दे सर्वत्वम् इति अस्ति खलु इति मन्यामहे सर्वः इति। तत्र सर्वशब्दस्य अवयवम् अपि अभिप्रेतं वर्तते चेत्, अवयवः तस्य अभिप्रायरूपेण तिष्ठति चेत् तदा किं भवति? एकशब्दात् एकवचनानाम् उत्पत्तिर्भवति इति कारणेन असर्वविभक्तिः इति वक्तुं न शक्यते तदा। तत्र कीदृशः अर्थः अभिप्रेतः इति चेत् ईदृशः यः असर्वविभक्तिः इत्युक्ते एकापि विभक्तिः तस्मात् नोत्पद्येत इति। अवगतं वा? कः अर्थः इति चेत् निरवशेषः इत्यर्थः। निरवशेषा सर्वा। येषां त्रयाणां वचनानां विभक्तिः इति संज्ञा कृता, तानि सर्वाणि यतः नोत्पद्यन्ते इत्यर्थः। येषां त्रयाणां वचनानां विभक्तिः इति संज्ञा कृता, एवं खलु। एकवचन बहुवचनानां सर्वेषामपि वचनानां विभक्तिः इति संज्ञा कृता वर्तते। तानि सर्वाणि यतः नोत्पद्यन्ते निरवशेषरूपेण। सुबन्तम् एव न इत्यर्थं वा? एक्साक्ट्लि सत्यं। नाम प्रयोगे तादृशं भवति, प्रयोगे तादृशः शब्दः दृश्यते यत्र एका अपि विभक्तिः तस्मात् न दृश्यते। तादृशः कश्चित् तद्धितान्तः वर्तते। तथा दर्शनमस्ति। तादृशानां तद्धितानाम् अनेन अव्ययसंज्ञा विधीयते। अत्र कश्चित् इतरेतराश्रयः इव भवति। अव्ययसंज्ञा अस्ति इति कारणेन लोके सुबन्तानां दर्शनं न भवति, सुपां दर्शनं न भवति। सुपां दर्शनं नास्ति इति कृत्वा अव्ययसंज्ञा विधीयते। एवं काचित् व्यवस्था अत्र द्रष्टव्या भवति। अव्ययसंज्ञा अस्ति इति कारणेन तद्धितः असर्वविभक्तिः, असर्वविभक्तिः अस्ति इति कारणेन अस्य अव्ययसंज्ञा। इतरेतराश्रितमिव अस्ति इदं सूत्रम्। अवगतं वा? आम्। निरवशेषेण यस्मात् विभक्तेः उत्पत्तिर्न भवति, एकापि विभक्तिः तस्मात् न उत्पद्येत, सः तद्धितः असर्वविभक्तिः तद्धितः, तस्य अव्ययसंज्ञा भवति। अवगतं वा? उदाहरणानि पश्यामः। ततः, यतः, तत्र, यत्र, तदा, यदा, सर्वदा, सदा इति एतानि उदाहरणानि दत्तानि उक्तौ। ततः कथं भवति? ततः अथवा यतः तत् इति प्रत्ययः, तस्मात्
ओ ङसि न। ङसि प्रत्ययः क्षम्यतां ङसि हाँ चतुर्थी विभक्ति है ना पंचमी विभक्ति ङसि भ्याम्भ्यस् ङसि इति प्रयोक्तव्यमासीत् ङसि इति मुद्रितं क्षम्यतां तस्मात् किं भवति ङसि प्रत्ययात् तसिल् इति प्रत्ययः भवति पंचम्याः तसिल् इति अत्र टङ्कने दोषः जातः अत्र दोषः वर्तते अत्र दोषः वर्तते तत्र ङसि ङसि इति कर्तव्ये ङस् इति कृतं पञ्चम्यन्तात् प्रातिपदिकात् किं भवति तसिल् इति प्रत्ययः भवति तत्र पञ्चम्यास्तसिल् इति सूत्रं पञ्चम्यन्तात् तसिल् इति प्रत्ययः तत्र संख्या दत्ता वर्तते कृपया अष्टाध्यायीं पश्यन्तु अत्र अष्टाध्यायी मध्ये कुत्र अस्ति पंचमाध्यायस्य तृतीयपादस्य सप्तमं सूत्रं पञ्चम्यास्तसिल् शुद्धं वा आम् तत्र प्राग्दिशो विभक्तिः इति सूत्रम् अनुवर्तते प्रथमसूत्र प्राग्दिशो विभक्ति प्राग्दिशो विभक्ति इति सूत्रम् अनुवर्तते अत्र तस्मिन् प्रकरणे पञ्चम्यास्तसिल् इति इदं सूत्रं तत्र पञ्चम्याः इति पञ्चमी विभक्तिः पञ्चम्यन्तात् प्रातिपदिकात् तसिल् इति प्रत्ययः भवति विभक्तिसंज्ञकश्च भवति तसिल् प्रत्ययस्य विभक्तिः इत्यपि संज्ञा वर्तते इदानीं तसिल् प्रत्ययस्य किम् अवशिष्यते तस् इति तद्धितसंज्ञश्च भवति अन्यत् प्रत्ययसंज्ञः तद्धितसंज्ञा अनन्तरं विभक्तिसंज्ञा च वर्तते तस् इत्यस्य तद्धितान्तत्वात् किं भवति प्रातिपदिकसंज्ञा प्रातिपदिकत्वात् सुको धातु प्रातिपदिकयोः इति ङसेः लुक् तत् प्लस् ङस् एवमस्ति स्थितिः अस्ति वा अनन्तरं किं भवति इदानीं तस् इति प्रत्ययस्य संज्ञा का वर्तते विभक्तिः इति संज्ञा वर्तते हाँ तस्य किं प्रयोजनं विभक्तिसंज्ञायाः किं प्रयोजनं त्यदादीनामः विभक्तौ परतः त्यदादिशब्दानां किं भवति अकारादेशो भवति त्यदादीनाम् अङ्गानाम् अ इति आदेशः भवति तसिल् इत्यस्य विभक्तिसंज्ञकायाः किमपि प्रमाणमस्ति वा महोदय तदस्ति खलु तत्र प्राग्दिशो विभक्तिः अनुवृत्ति प्राग्दिशो विभक्तिः इति सूत्रात् दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यो सप्तमी पंचमी प्रथमाभ्यः दिग्देशकालेषु अस्तातिः इति एकं सूत्रं वर्तते तस्मिन्नेव पञ्चमाध्यायस्य तृतीयपादस्य 26 वा 27 वा किमपि अस्ति 26 वा 27 वा सूत्रं तत् अस्ति वा तथा किं सूत्रं महोदय दिक्शब्देभ्यः सप्तमी पंचमी प्रथमाभ्यः दिग्देशकालेषु अस्तातिः इति सूत्रं तस्मिन्नेव प्रकरणे अग्रे 27 एव वा तत्र दिक् इति पदम् अस्ति खलु दिक् शब्देभ्यः इति दिक् शब्दात् प्राक् ये प्रत्ययाः विधीयन्ते तेषां विभक्तिः इति संज्ञा च विधीयते पञ्चमाध्यायस्य तृतीय पादे प्रथमसूत्रतः 26 सूत्रपर्यन्तं सर्वासां विभक्तिसंज्ञा विधीयते इति एवम् एवम् एवं तेषु प्रत्ययेषु तसिल् इत्यपि प्रत्ययः एकतमः तसिल् इति प्रत्ययस्य इदानीं विभक्तिसंज्ञा अस्ति अतः किं भवति तत् शब्दस्य त्यदादीनामः इति अकारादेशः भवति
यदि विभक्तिसंज्ञा न स्यात् तर्हि ततः इत्यत्र तत्तः इति स्यात् रूपम् खलु ततः इति रूपं तस्प्रत्ययान्तस्य ततः यतः यदि विभक्तिसंज्ञा तसिल् प्रत्ययस्य न स्यात् तदा तत् इति तथा एव तिष्ठति स्म अकारादेशः न भवति इदानीम् अकारादेशः प्राप्नोति तिदादीनामः इति अकारादेशे कृते पूर्वरूपं पररूपं सर्वं भवति तदनन्तरं तस् तद्धितश्च सर्वविभक्तिः इति सूत्रेण अव्ययसंज्ञा इदानीं तस्प्रत्ययान्तस्य तद्धितान्तस्य अत्र पररूपम् अतो गुणे अतो गुणे तद्धितश्च सर्वविभक्तिः इति अव्ययसंज्ञा भवति तदनन्तरं प्रातिपदिकसंज्ञा तस्य अव्ययादाप्सुपः इति सुपः लुक् प्रातिपदिकसंज्ञा सुबुत्पत्तिः सुपः लुक् सकारस्य विसर्गः ततः एवं यतः यत् शब्दात् यतः अत्र ङसि इति प्रयोक्तव्यं ङस् इति उपयुक्तं तदेकम् अयं दोषः अस्तु अग्रे तत्र यत्र तत् प्रकरणं पश्यन्तु कृपया पञ्चमाध्यायस्य तृतीयपादस्य तत्र सूत्रं वर्तते पञ्चम्यास्तसिल् तस्य अनन्तरं किं तसेश्च पर्यभिभ्यां च सप्तम्यास् त्रल् इति प्रत्ययः विधीयते कस्मात् भवति त्रल् प्रत्ययः सप्तम्यन्तात् तत्र इत्यस्य कः अर्थः सप्तमी विभक्ति तत्र इत्युक्ते तस्मिन् स्थाने तस्मिन् इति प्रयोक्तव्ये तत्र इति तस्मिन् सप्तम्यर्थे विद्यते तत्र तत्र शब्दस्य प्रयोगः भवति तत् प्लस् ङि सप्तम्यर्थे सप्तम्यन्तं प्रातिपदिकं तस्मात् त्रल् इति प्रत्ययः भवति सप्तम्याः त्रल् इति एवं वा अग्रे किं भवति सुपो धातु प्रातिपदिकयोः तदनन्तरं सिदादीनामः और अतो गुणे तद्धितश्च सर्वविभक्तिः अव्ययदाप्सुपः तत्र सु तत्र इत्येव तिष्ठति सुपः लुक् भवति तत्र इत्येव तिष्ठति अवगतं वा इधर त्रल प्रत्यय सिर्फ ये सप्तमी विभक्ति के परे आने के वजह से ये तद्धितश्च सर्वविभक्ति ही ये सूत्र का विधान हो रहा है ऐसा है ना सप्तम्यंत प्रातिपदिक होना चाहिए तत् शब्द के बाद वो सप्तम्यंत होना चाहिए उसके बाद ही त्रल होगा सो त्रल प्रत्यय क्योंकि ये सिर्फ एक ही सप्तम्यंत प्रातिपदिक के उसके बाद आ रहा है इसीलिए तद्धितश्च सर्वविभक्ति एवं नास्ति तत्र तत्र शब्दस्य प्रयोगः यत्र यत्र दृश्यते तत्र सर्वत्र सर्वाविभक्तिः न उत्पद्यते असर्वविभक्तिः वर्तते अतः अस्य असर्वविभक्तिस्तद्धितः इति कृत्वा असर्वविभक्तिः तद्धितः इति कृत्वा तत्र अव्ययसंज्ञा विधीयते तत्र परिगणनं कृतं महाभाष्ये तद्धितश्च सर्वविभक्तिः इत्यत्र कुत्र कुत्र एतादृशाः प्रत्ययाः दृश्यन्ते इत्यत्र परिगणनं कृतं वर्तते एते प्रत्ययाः सन्ति खलु तसिल् प्रत्ययः तसि प्रत्ययः त्रल् प्रत्ययः एते प्रत्ययाः अस्मिन् प्रकरणे प्राग्दिशीयः प्राग्दिशो विभक्तिः इति अस्मिन् प्रकरणे ये प्रत्ययाः विधीयन्ते ते सर्वविभक्तिस्तद्धिताः इति कृत्वा तत्र परिगणनं कृतं they have been counted एते प्रत्ययाः असर्वविभक्तिस्तद्धिताः इति एते तद्धिताः असर्वविभक्तिस्तद्धिताः इति कृत्वा तत्र परिगणनं कृतं वर्तते भाष्ये तस्यैव व्याख्यानं
यतोहि अत्र इतरेतराश्रितं भवति खलु। अव्ययसंज्ञा यदा भवति तदा एव सर्वाविभक्तिः नोत्पद्यते, सर्वाविभक्तिर्नोत्पद्यते, नो चेत् विभक्तिप्रयोगः स्यात्। अव्ययसंज्ञा यावत्पर्यन्तं न भवति तावत्पर्यन्तं विभक्ति उत्पत्तिर्भवत्येव। विभक्तेः उत्पत्तिर्भवति चेत् तर्हि अव्ययसंज्ञा न प्राप्नोति। इतरेतराश्रयदोषवारणार्थं तत्र भाष्ये परिगणनमपि कृतं वर्तते। एते प्रत्ययाः असर्वविभक्तिप्रत्ययाः, असर्वविभक्तिस्तद्धिताः इति कृत्वा अवगतं वा? इदम् अवगतं वा? तत्र यत्र तदनन्तरं तदा यदा अस्मिन्नेव प्रकरणे दा इति किमपि दृश्यते वा? पश्यन्तु कृपया। तदो दा च न तस्मात् पूर्वं दानी च सप्तम्यास्त्रल् अग्रे इदमोहः किमोत वाह च छन्दसि इतराभ्योऽपि दृश्यन्ते सर्वैकान्यकियन्तदः काले दा। आम् इत्यत्र काले दा इति सर्व एक अन्य किं यत् तत् एतेभ्यः किं भवति? काले अर्थे दा इति प्रत्ययः भवति। तत्र किम् अनुवर्तते? सप्तम्यास्त्रल् इति सूत्रात् सप्तम्याः इति अनुवर्तते। सप्तम्यन्तात् प्रातिपदिकात् काले अर्थे दा इति प्रत्ययः भवति। सः सप्तम्यन्तप्रातिपदिकः के भवन्ति इति चेत् सर्वशब्दात्। सर्वशब्दः यदा सप्तम्यन्तो भवति तदा तस्मात् सप्तम्यन्तात् सर्वशब्दात् दा इति प्रत्ययः भवति काले। किं शब्दात्? एकशब्दात्, अन्यशब्दात्, यत् शब्दात् तत् शब्दाच्च। यदा एते शब्दाः अथवा एते प्रातिपदिकाः एतानि प्रातिपदिकानि यदा सप्तम्यन्तानि भवन्ति तदा काले इत्यस्मिन् अर्थे दा इति प्रत्ययः भवति तेभ्यः। अत्र तस्मिन् काले इति तदा, तदा यस्मिन् काले इति यदा। कस्मिन् काले कदा, एकदा कस्मिन् काले कदा, एकस्मिन् काले एकदा, सर्वस्मिन् काले सर्वदा। अन्य इत्यस्य किं भवति महोदय? अन्यस्मिन् काले, अदर् टैम्, अन्यस्मिन् काले नाम अन्यदा इति भवति वा? अन्यदा इति भवति। एवं करोतु। अन्यदा न श्रुतम्। अन्यदा इति प्रयोगः वर्तते। एवं इदानीं तत् शब्दात् सप्तम्यन्तात् काले इत्यस्मिन् अर्थे दा इति प्रत्ययः भवति। सर्वैकान्य किं यत्तदः कालेद। दीर्घः मुद्रितः वा? ओके, अयमपि कः दोषः? सर्वैकान्या किं यत्तदः कालेद। तत्र कालेऽस्मिन् अर्थे दा इति प्रत्ययः भिद्यते। तदनन्तरं किं भवति? पुनः उच्यतां किं किं जायते इदानीं? सुपो धातु प्रातिपदिकयोः प्रातिपदिकसंज्ञा सुपः लुक्। तदनन्तरं नामः तदिदृश्या सर्वविभक्तिः अव्ययसंज्ञा भवति। तदा अव्ययादाप्सुपः तदा इति रूपम्। अवगतं वा? तस्मिन् काले इत्यस्मिन् अर्थे तदा, सर्वस्मिन् यस्मिन् काले इत्यस्मिन् अर्थे यदा। यत् शब्दादपि एवमेव रूपम्। अवगतं वा? अव्ययसंज्ञायाः इदं प्रयोजनं सुप्लुक्। सर्वस्मिन् काले सर्वदा सदा। सर्वस्मिन् काले कस्मात् सूत्रात् दा इति प्रत्ययः भवति? सर्वैकान्य किं यत्तदा कालेद। सर्वशब्दात् सप्तम्यन्तात् दा इति प्रत्ययः भवति काले अर्थे। अनन्तरं किं भवति? अस्मिन् प्रकरणे एकं सूत्रं वर्तते।
आदौ पश्यतां किमस्ति प्राग्दिशो विभक्तिः किं सर्वनाम किं बहुभ्यो सर्वनाम द्व्यादिभ्यः बहुभ्यो द्व्यादिभ्यः इदम इदम् इत् एदैतौ रथोः एतैतौ रथौ एतदोन् एतदोन् सर्वस्य सर्वस्य सोऽन्यतरस्यां दि सोऽन्यतरस्यां दि इति दि सूत्रं वर्तते। अस्य सूत्रस्य सञ्चारः इदानीं भवति अत्र सर्वशब्दात् ङि प्राक् सर्वं जातमत्र ङेः लुक् भवति सर्व प्लस् दा इति स्थितिः एवं वा। इदानीं सर्वस्य सो अन्यतरस्यां दि इति सूत्रं दि इति दा इत्यस्य सप्तमी विभक्तिः दि एवं वा। दा इत्यस्य आतो लोप इति च इति कृत्वा न आतो सारी आतो धातो आतः इति योगविभागः क्रियते अतः लोपे जाते सप्तमी विभक्तौ दा इत्यस्य दि इति रूपं दादौ प्रत्यये परे इत्यर्थः। अस्मिन् प्रकरणे यः दकारादिः प्रत्ययः भवति तस्मिन् परे दि परे सर्वस्य स इति आदेशः भवति सः सकारादेशः भवति। अत्र सप्तमी विभक्तिः विशेषणं वा वान्तो इ प्रत्यये तथा दा इत्यस्य सप्तमी विभक्तिः अथवा दकारादौ प्रत्यये परे दकारादौ प्रत्यये परे क्षम्यतां दादौ प्रत्यये परे दु इति प्रातिपदिकं तस्य सप्तमी विभक्तिः दि दकारादौ प्रत्यये परे किं भवति सर्वस्य स इति आदेशः भवति। अन्यतरस्याम् इत्युक्ते विकल्पेन भवति इत्यर्थः। तेन सर्वशब्दस्य स इति आदेशः तदनन्तरं दा सदा तद्धितश्च सर्वभक्तिः इति अव्ययसंज्ञा सुपः लुक् अव्यया सुपः सदा इति रूपम्। यदा सर्वस्य सोऽन्यतरस्यां दि इति सादेशः न भवति तदा सर्वदा इति भवति सर्वदा इत्येव। अवगतं वा? यस्मिन् पक्षे सर्वस्य सोऽन्यतरस्यां दि इति आदेशः भवति तदा सदा यस्मिन् पक्षे सर्वस्य सादेशः न भवति तदा सर्वदा। अवगतं वा? अस्तु एतानि उदाहरणानि ततः यतः तत्र यत्र तदा यदा सर्वदा सदा एतानि तद्धितश्च सर्वविभक्तिः इत्यस्य उदाहरणानि। इदानीं प्रत्युदाहरणानि पश्यामः। यदि अस्मिन् सूत्रे केवलम् असर्वविभक्तिः इति वदामः तद्धितः इति नास्ति इति मन्यामहे तदा किं भवति एकः द्वौ त्रयः इति एतेषामपि अव्ययसंज्ञा प्राप्नोति। कुतः एतेपि असर्वविभक्तिः एते शब्दाः असर्वविभक्तिसंज्ञकाः खलु। एकशब्दादपि सर्वाविभक्तिः नोत्पद्यते। केवलम् एकवचनसंज्ञकानां विभक्तीनाम् उत्पत्तिर्भवति एकशब्दात् द्विशब्दात् द्विवचनसंज्ञकानाम् उत्पत्तिर्भवति त्रिशब्दात् बहुवचनसंज्ञकानाम् उत्पत्तिर्भवति एवं च कृत्वा एकशब्दः असर्वविभक्तिः। अतः तद्धितग्रहणं कर्तव्यं नो चेत् असर्वविभक्तिः अव्ययसंज्ञको भवति इति कृत्वा एकशब्दस्यापि अव्ययसंज्ञा प्राप्नोति तदा दोषः किं कः दोषः? अव्ययसंज्ञा आगच्छति एक द्वि त्रय इत्यस्य। तत्र अव्ययसंज्ञायां सत्यां एकम् इति एक इत्येव श्रूयेत। एकः इत्यस्मिन् स्थाने एक इत्येव श्रूयेत। द्वौ इति प्रयोगः न स्यात् द्वि इत्येव प्रयोगः स्यात् एवम्। एतेभ्यः अपि न सर्वासां विभक्तीनाम् उत्पत्तिर्भवति अतः तद्धितग्रहणम् अवश्यं कर्तव्यं नो चेत् अत्रापि अधिकप्रसङ्गः स्यात्। अतिप्रसक्तिः अतिव्याप्तिदोषः अत्रापि स्यात् खलु। इदानीम् असर्वविभक्तिः इति किम्? यदि केवलं सूत्रे तद्धितः अव्ययम् इति कुर्मः चेत् तर्हि कः दोषः स्यात्?
ये तद्धितान्ताः शब्दाः सन्ति तेषां सर्वेषामपि अव्ययसंज्ञा प्राप्नोति खलु। असर्वविभक्तिः इति पदं नास्ति। सूत्रं किमस्ति? तद्धितः तद्धितश्च इति। तद्धितश्च किं भवति? अव्ययसंज्ञं भवति। नाम तद्धितान्तस्य शब्दस्य अव्ययसंज्ञा भवति इति कृत्वा ये तद्धितान्ताः शब्दाः सन्ति लोके तेषां सर्वेषां किं भवति? अव्ययसंज्ञा प्राप्नोति। औपगवः औपगवौ औपगवाः। कः अर्थः औपगवः इत्यस्य? उपगु नाम के ओहो अपत्यं पुमान् उपगोरपत्यं पुमान् इति औपगवः। तत्र सर्वेषां विभक्तीनां श्रवणं भवति, परन्तु तेषामपि किं महोदय उपगवः इति? उपगु इति गोसमीपं कोऽपि तिष्ठति उपगु तस्य अपत्यं गोपालकस्य पुत्रः इत्यर्थ। औपगवः औपगवौ औपगवाः इत्यत्र सर्वासां विभक्तीनां श्रवणम् अस्ति। यदि अत्र केवलः तद्धितः इति शब्दः स्यात्, असर्वविभक्तिः इति तस्य विशेषकं पदं न स्यात्, तदा एतेषामपि अव्ययसंज्ञा प्राप्नोति, दोषाय भवति। औपगवः औपगवौ औपगवाः। तद्धितान्तम् आत्तस्य अवयवत्वे अत्रापि संज्ञाप्रसक्तिः स्यात्, अतिव्याप्तिदोषः। तद्वारणार्थम् असर्वविभक्तिः इत्यपि विशेषणं योजितं तद्धितः इत्यस्य। कीदृशः तद्धितः अव्ययसंज्ञको भवति इति चेत् असर्वविभक्तिस्तद्धितः भवति। अवगतं वा? समाप्तमिदं सूत्रं। तद्धितश्च सर्वविभक्तिः। अग्रे इदानीम् अव्ययसंज्ञा प्रारब्धा वर्तते खलु। आदिमं सूत्रं किम् अव्ययसंज्ञाविधायकस्य? सर्वादीनि सर्वनामानि। तत्र गणः कश्चित् पठितः सर्वादीनि खलु। सर्वादीनि सर्वनामानि, क्षम्यतां, स्वरादिनिपातम् अव्ययम्, क्षम्यतां, स्वरादिनिपातम् अव्ययम् इति तत्र गणः कश्चित् निर्दिष्टः वर्तते, स्वरादि खलु। अनन्तरं किं कृतं सूत्रकारेण? प्रत्ययान्तानां संज्ञाविधानं कृतं खलु। साक्षात् शब्दान् उच्चार्य तत्र एतेषां शब्दानाम् अव्ययसंज्ञा भवति इति उक्तवान्। कुत्र? स्वरादिनिपातम् अव्ययम् इत्यत्र साक्षात् तत्र शब्दाः पठिताः वर्तन्ते गणे। तदनन्तरं किं कृतवान्? प्रत्ययान्तानां विषये अव्ययसंज्ञा भवति इति वदति। तत्र आदिमः प्रत्ययः कः स्वीकृतः इति चेत् तद्धितश्च सर्वविभक्तिः इति कृत्वा तद्धितानां ग्रहणं कृतवान्। कुतः इति चेत् तत्र बहवः तादृशाः तद्धिताः सन्ति ये अव्ययसंज्ञायाः विषयीभूताः तिष्ठन्ति। इदानीं कृत्प्रत्ययस्य ग्रहणं करोतु। कृन्मेजन्तः इति कृत्संज्ञाधिकारे, कृत् इत्यधिकारे, कृत् इति कुत्र भवति? कृत्संज्ञा, कृत् इति संज्ञा कस्य? अथवा कः आरभ्य कुत्र पर्यन्तमस्ति? तृतीयाध्यायस्य। तृतीयाध्यायस्य कृदतिङ् इति सूत्रं खलु। कृदतिङ् इति सूत्रं तृतीयाध्यायस्य प्रथमपादस्य इदं सूत्रं कृदतिङ्। 91तमं स्यात्। ततः आरभ्य कियत्पर्यन्तमस्ति कृदधिकारः? तृतीय अध्याय सम्पूर्णमस्ति वा? नास्ति। लस्य इति प्राक्। तृतीयाध्यायस्य चतुर्थपादे तावत् लस्य इति एकं सूत्रं वर्तते। तस्मात् प्राक् कृत् इति संज्ञा प्रसृता भवति। तत्र ये मकारान्ताः एवं ये एजन्ताश्च तेषां किं भवति? अव्ययसंज्ञा भवति इति इदं सूत्रम्।
तत्र तृतीयाध्यायस्य चतुर्थपादे विहिताः सेन् प्रभृतयः प्रत्ययाः पश्यन्तु कृपया तृतीयाध्यायस्य चतुर्थपादम् एकवारं लब्धं वा? तत्र किं महोदय? तत्र तुमर्थे से नसे से सिक्कसेन इति सूत्रमेकं वर्तते। नवमं सूत्रं तुमर्थे नवमं से हा तत्र तुमर्थे तुमर्थो नाम भावः। भावे किं भवति? धातोः से सेन् असे असेन् कसे क्षे कसेन् अध्यै अध्ययन् इति एवं कृत्वा तत्र प्रत्ययाः विधीयन्ते। तत्र अग्रेपि तादृशाः प्रत्ययाः भवन्ति। कृत्यार्थे तवैकेन् केन्यत्वनः 14th अग्रे तत्रैव आभीक्ष्ण्ये नमुल् च स्वादुमि नमुल् 22nd एते तादृशाः प्रत्ययाः कर्मण्याक्रोशे क्रियाः खमुय् दृष्टं वा? एते प्रत्ययाः कीदृशाः सन्ति इति चेत् अथवा एजन्ताः सन्ति अथवा मान्ताः सन्ति, मकारान्ताः सन्ति खलु। से प्रत्ययः कीदृशः इति चेत् एकारान्तः एजन्तः। अध्यै इति प्रत्ययः वर्तते ऐकारान्तः एजन्तः एवं। नमुल् शकी नमुल् कमुलौ तत्र नमुल् कमुल् प्रत्ययः मकारान्तौ। एवं च एतादृशाः प्रत्ययाः सन्ति ये एजन्ताः अथवा मान्ताः। आधिक्येन अत्र उक्ताः प्रत्ययाः मान्ताः सन्ति अथवा एजन्ताः सन्ति। तान् उद्दिश्य इदं सूत्रम् आरच्यते सूत्रकारेण। अवगतं वा? कृन्मेजन्तः अव्ययम् इति अत्रापि अनुवर्तते। अत्रापि इदं बोध्यं किं संज्ञाविधौ प्रत्ययग्रहणे तदन्तविधिर्नास्ति इति परिभाषा न प्रवर्तते इति। केवलस्य कृत् प्रत्ययस्य अव्ययसंज्ञा न भवति। एकारान्तः यः कृत् मकारान्तः यः कृत् तस्य अव्ययसंज्ञा भवति इति न वक्तव्यम्। एजन्तः कृदन्तः इत्येव व्याख्यानं कर्तव्यम्। भवतु वा? पश्यामः। वृत्तिः का वृत्तिः? कृद्यो मकारान्तः एजन्तश्च तदन्तं शब्दरूपम् अव्ययसंज्ञं भवति। अत्र द्विवारम् अन्तशब्दस्य ग्रहणम्। एकः अन्तशब्दस्तावत् सूत्रे एव वर्तते। कृन्मेजन्तः अन्तः शब्दः तावत् सूत्रे एव वर्तते। तस्य एकवारं प्रयोगं कृतं। येन विधिस्तदन्तस्य इति पुनः उपयुज्यते। अतः द्विवारम् अन्तशब्दस्य ग्रहणं दृश्यते। कृद्यो मकारान्तः इत्यत्रापि अन्तः तदन्तं पुनः अन्तशब्दः तदन्तविधि। कृद्यो मकारान्तः एजन्तश्च तदन्तं शब्दरूपम् अव्ययसंज्ञं भवति। अवगतं वा? सूत्रार्थः अवगतो वा? मकारान्तः यः कृत् तदन्तं शब्दरूपं तादृशं मकारान्तं शब्दरूपं किं भवति? अव्ययसंज्ञं भवति। यः कृदन्तः मकारान्तः भवति तस्य अव्ययसंज्ञा भवति इति सूत्रार्थः। एवम् एजन्तः। उदाहरणानि स्वादुङ्कारं भुङ्क्ते संपन्नङ्कारं स्वादुमिणमुल् स्वादुमिणमुल् सत्यं सत्यं उदाहरणं संपन्नङ्कारं भुङ्क्ते लवणङ्कारं भुङ्क्ते नाम किम् अर्थः किं महोदय? पश्यामः पश्यामः स्वादङ्कारं भुङ्क्ते इत्यत्र एते मकारान्तस्य उदाहरणानि मान्ताः। एते सर्वे मान्ताः सन्ति खलु। स्वादङ्कारं कारम् इत्यत्र मकारः दृश्यते। स्वादङ्कारं
पश्यामः किं भवति किं किमस्ति इति। स्वादङ्कारं भुङ्क्ते अस्य को अर्थः? स्वादुं कृत्वा भुङ्क्ते इत्यर्थः। स्वादुमि नमुल् इति सूत्रं वर्तते, अस्ति वा तत्र? स्वादुमि नमुल् तत्र एकं सूत्रम् अनुवर्तते। किं सूत्रं? समानकर्तृकयोः पूर्वकाले। स्वादुमि उपपदे मध्ये क्री इति क्रियः इति पदं वर्तते। कर्मणि आक्रोशे क्रियः खमुय् इति। लब्धं वा? समानकर्तृकयोः पूर्वकाले, अष्टाध्यायीं पश्यन्तु कृपया। समानकर्तृकयोः पूर्वकाले इति अनुवर्तते। कर्मण्याक्रोशे क्रियः खमुय् इति सूत्रे इति सूत्रात् क्रियः इति पदम् अनुवर्तते। स्वादुमि नमुल्, स्वादुमि समानकर्तृकयोः पूर्वकाले क्रियः नमुल् प्रत्ययो भवति इति सूत्रार्थः। स्वादुम् इति उपपदे पुनः पुनः भुङ्क्ते इति अर्थः भवति वा? भुङ्क्ते इति एवं प्रयुक्तमस्ति केवलं। स्वादङ्कारं तत्र किमर्थं भुङ्क्ते इति प्रयोगः कर्तव्यः इति पश्यामः। अत्र भुजधातोः कर्ता कः? एकः वर्तते, स एव कर्ता स्वादुकारस्यापि। यः स्वादुं करोति सः एव भुङ्क्ते। अन्यः स्वादु पचति, अन्यः भुङ्क्ते इति तथा न। पाचकः पचति, स्वादु पचति, तस्य भोजनम् अन्यः करोति इति चेत् तत्र व्यवहारः नास्ति। एष एव स्वादमपि कुर्यात्, स एव भुजक्रियायाः अपि कर्ता स्यात्। तदा एव भवति समानः कर्ता ययोः। अत्र कृ धातोरपि कर्ता सः एव, भुजक्रियायाः अपि कर्ता अपि स एव, एकः एव समानकर्ता। तत्र पूर्वकाले वर्तमानात् कृ धातोः किं भवति? नमुल् इति प्रत्ययः भवति। कदा भवति? स्वादुम् इत्यस्मिन् उपपदे। अवगतं वा? स्वादुमि उपपदे किं भवति? क्री इति धातोः नमुल् प्रत्ययः भवति पूर्वकाले अर्थे। यदि स एव कर्ता द्वयोः, भुजक्रियायाः करोति क्रियायाश्च, तदा पूर्वकाले वर्तमानात् कृ धातोः किं भवति? नमुल् इति प्रत्ययः भवति। इदानीं किं स्यात्? स्वादुं कृ अम् विभक्तेः लुग् भवति। तदनन्तरं नमुल् प्रत्ययः कीदृशः? नित् प्रत्ययः, एवं वा? नकारः इत् भवति नमुल् प्रत्ययस्य। अचोनिति वृद्धिर्भवति। कृ इति धातुः इदानीं कार् इति रूपं, कृ इत्यस्य कार्। तदनन्तरं स्वादुं कार् अम्, स्वादुं कारम्, मोनुस्वारः अनुस्वारस्य एकसपदः, स्वादुं कारम्। इदानीं स्वादुङ्कारम् इति मकारान्तम् अस्ति। कृदन्तमस्ति वा? कृदन्तमपि अस्ति। कृन्मेजन्तः इति सूत्रस्य विषयः इदानीं भवति वा? स्वादुङ्कारम्। कृत्ययः मकारान्तः, मकारान्तः कृत् अस्ति वा? अयम् अम् प्रत्ययः मकारान्तः कृत् अस्ति वा? तदन्तं स्वादुङ्कारम् कृद्यो मान्तः तदन्तम् अथवा तदन्तः शब्दः, तदन्तं शब्दरूपं स्वादुङ्कारम् इति। तस्य किं भवति? अव्ययसंज्ञा भवति। अव्ययसंज्ञा अस्ति इति कारणेन अव्ययादांशः इति लुक् भवति। स्वादुङ्कारम्,
स्वादुङ्कारम् इति केवलः प्रयोगः न करणीयः। कुतः? क्रि धातुः पूर्वकालिकप्रत्ययोदोतनार्थं प्रयुक्तः इत्युक्ते अपरकालिकः कश्चित् अपरकालिका क्रिया अपरकालिका या काचित् क्रिया अस्ति इति तत्र अवगम्यते खलु। समानकर्तृकयोः पूर्वकाले इति कृत्वा पूर्वकालिकां क्रियां द्योतयितुम् अत्र क्रि धातुः इत्युक्ते तत्र अपरकालिका काचित् क्रिया अस्ति इति गम्यते। अतः स्वादुङ्कारं भुङ्क्ते इत्येव प्रयोगः करणीयः। केवलं स्वादुङ्कारं स्वादुं कृत्वा इत्यर्थः स्यात्। स्वादुं कृत्वा किं करोति? भुङ्क्ते वा अथवा क्षिपति वा परित्यजति वा किमपि तत्र प्रयोगः कर्तव्यः। या काचित् तिङन्तस्य प्रयोगः यस्य कस्यचित् तिङन्तस्य प्रयोगः अवश्यं करणीयः। अवगतं वा? स्वादुङ्कारं भुङ्क्ते। तत्र स्वादुमि नमुल् इति सूत्रं वर्तते खलु। स्वादुमि नमुल् तस्मिन् सूत्रे स्वादुमि उपपदे इत्युक्तं। स्वादुवाचकाः बहवः शब्दाः सन्ति। तेषां सर्वेषां तत्र ग्रहणं कर्तव्यं। कथं भवति तथा? अस्मिन् सूत्रे अथवा अस्मिन् शास्त्रे व्याकरणशास्त्रे शब्दस्य यदा ग्रहणं करोति सूत्रकारः तस्य अर्थस्य ग्रहणं भवति वा अत्र शास्त्रे? न खलु, शब्दशास्त्रमस्ति। अस्मिन् शास्त्रे शब्दः एव गृह्यते न तु तस्य अर्थः खलु। स्वं रूपं शब्दसंज्ञा इति नियमः वर्तते। तं नियमं बाधित्वा अत्र व्याख्यानं क्रियते। स्वादुमि इति अर्थग्रहणं। तेन स्वादुवाचकाः ये शब्दाः भवन्ति तेषां सर्वेषामपि ग्रहणं भवति। अत्र व्याख्यानं तथा क्रियते। महाभाष्यकारः अपि तथा करोति। अतः स्वादुमि नमुल् इत्यत्र अर्थग्रहणं तेन सम्पन्नं लवणम् इत्यादि सर्वेषामपि तत्र ग्रहणं भवति। स्वादुमि नमुल् इति सूत्रादेव। स्वरूपं शब्दस्य शब्दसंज्ञा। इसके होते हुए भी यहाँ स्वादुमि इस पद में अर्थग्रहणं कर्तव्यम् इति उक्तम्। स्वादुमि इत्यत्र स्वादु अर्थकानां शब्दानां प्रयोगे अथवा तेषाम् उपपदे किं भवति? नमुल् प्रत्ययः भवति क्रि धातौ। तेषु उपपदेषु नमुल् प्रत्ययः भवति इति सूत्रार्थः। अतः सम्पन्नं लवणम् इत्यादीषामपि ग्रहणं तत्र भवति। अवगतं वा? वो जो सूत्र समरूपम शब्दस्य शब्दसंज्ञा, उसका अर्थ एक बार बता सकते हैं? अस्मिन् शास्त्रे शब्दस्य स्वं रूपम् एव संज्ञा। ओके। लोके किं भवति? यदा यदा शब्दप्रयोगः भवति तदा तदा अर्थस्य भानं भवति खलु। इदानीम् अहं पुस्तकम् आनयन्तु इति वदामि। तर्हि भवन्तः किम् आनयन्ति? पकारम् उकारम् एवम् आनयन्ति वा? नानयन्ति खलु। द्रव्यस्य आनयनं भवति खलु। पुस्तकशब्देन वाच्यः यः अर्थः द्रव्यरूपः तस्य आनयनं भवति खलु। एवम् अत्रापि यदि अग्नेर्ढक् इति सूत्रं वर्तते। लोके यथा प्रयोगः अग्निशब्दस्य प्रयोगः यत्र यत्र भवति तदा अग्निं प्रज्वाल्य पूजां कुर्यात् इति वाक्यं वर्तते इति मन्यामहे। अग्निं प्रज्वाल्य पूजां कुर्यात् इत्यस्मिन् वाक्ये लोके प्रयोगे कथं भवति? लौकिके प्रयोगे अग्निं प्रज्वाल्य इत्यस्य कः अर्थः? अग्नेः खलु। एवमेव अग्नेर्ढक् इति सूत्रे अग्निपदार्थे ढक् प्रत्ययस्य विधानं कर्तुं शक्यते वा? न। तर्हि अतः इदं सूत्रम् अस्मिन् शास्त्रे शब्दस्य यः अर्थः प्रसिद्धार्थः पदार्थः द्रव्यरूपः
सः न स्वीकर्तव्यः अपितु शब्दस्य स्वं रूपम् अकार इकारादि रूपं वर्णरूपं स एव संज्ञा अर्थस्य शब्दस्य स्वं रूपमेव संज्ञा इति व्याख्यानं क्रियते। एवं स्वादुमि इति स्वादुशब्दः कुत्र प्रयुज्यते लोके? रसे खलु? रस अर्थे स्वादु करोति, अत्यन्तं समीचीनं करोति। लवणादिषु रसेषु अयं स्वादुशब्दः प्रयुज्यते। स्वादु अस्ति, स्वादु इति एवं कृत्वा तत्र प्रयोगः क्रियते। अर्थः कः इति चेत् रसादयः अर्थाः स्वादुशब्दस्य। परन्तु अस्मिन् शास्त्रे यदा स्वादुमि नमुल् इति सूत्रं करोति सूत्रकारः, तदा स्वादुशब्दस्य एव ग्रहणं कर्तव्यं, न तु तद्वाचकानाम् अर्थानाम् अथवा तत् पर्यायवाच्यशब्दानां खलु। स्वादुशब्दादेव नमुल् भवति, न तु अन्यशब्दात्। एतं नियमं बाधित्वा अत्र अर्थग्रहणं कर्तव्यम् इति महाभाष्यस्य आशयः, भाष्यकारस्य आशयः। स्वादुमि नमुल् इत्यत्र अर्थग्रहणं कर्तव्यं। यद्यपि अत्र स्वरूपं शब्दस्य शब्दसंज्ञाते शब्दः एव गृह्यते, तथापि अर्थग्रहणं कर्तव्यं। तेन सम्पन्नङ्कारं लवणङ्कारम् इत्यादीनामपि सिद्धिर्भवति। अवगतं वा? इदानीं मकारान्तस्य उदाहरणानि दृष्टानि। कानि? सम्पन्नङ्कारं भुङ्क्ते, स्वादुङ्कारं भुङ्क्ते, लवणङ्कारं भुङ्क्ते। इदानीं एजन्तानाम् उदाहरणानि। वक्षे राजः, तावामेषे रथानां, कृत्वे दक्षाय जीवसे, जोक्पश्येमसु जोक् च सूर्यं दृशे इति एतानि उदाहरणानि एजन्तानाम्। एते कृत्संज्ञकाः कीदृशाः सन्ति? एजन्ताः सन्ति। वैदिकप्रयोगः वा? वैदिकाः प्रायेण वैदिकाः। पश्यामः। वक्षेराजः, अत्र वचपरिभाषणे इति धातोः तुमर्थे नाम भावे इत्यस्मिन् अर्थे से प्रत्ययः। तत्र सूत्रं नवमं सूत्रं तुमर्थे से सेन से। तस्मात् सूत्रात् से इति प्रत्ययः भवति। वच धातोः से इति प्रत्ययः। से प्रत्ययः यद्यपि आर्धधातुकसंज्ञकः वलादिश्च, तथापि अत्र इडागमः न भवति। कुतः? वच धातुः अनिट् अस्ति। अनिट् अस्ति। एवं वा? वच से इत्येव स्थितिः। तदनन्तरं किं भवति? चोः। झलादौ प्रत्यये परतः चवर्गस्य कवर्गादेशो भवति। एवं वा? वक् से तदनन्तरम् आदेशप्रत्ययोः वक्षे। वक्षे इति इदानीम् एजन्तः कृत्, एवं वा? एकारान्तः कृत् वर्तते। तस्य किं भवति? तदन्तस्य वक्षे इति शब्दस्य अव्ययसंज्ञा भवति। एजन्तः यः कृत् अथवा एकारान्तः यः कृत् तदन्तं शब्दरूपं किं भवति? अव्ययसंज्ञा भवति। वक्षे इत्यस्य इदानीम् अव्ययसंज्ञा अस्ति इति कारणेन सुपः लुग् भवति। अव्ययाद् अप्सुपः। वक्षे। वक्षे इत्यस्य कः अर्थः? वचनम् इत्यर्थः। अहं वदामि वदामि इति न, अहं वक्षे इति न। एतत् कन्फ्यूस् भवति महोदय। वदामि इति अर्थः न। अहम् अग्रे वक्ष्यामि इत्यस्मिन् अर्थे आत्मनेपदे प्रयोगे वक्षे तथा न। तथा न। वक्षे इत्यस्य अर्थः वचनम्।
वचनं राजः रायः नाम राजः रैः राजो राजः धनम् इत्यर्थः सम्पत्ति धनं वचनम् एव राजः धनं वचनमेव धनानि इत्यर्थः अक्षे राजः अवगतं वा वक्षे इति रूपं तदनन्तरं तावामेषे रथानाम् तावामेषे रथानाम् तावामेषे रथानाम् इति प्रयोगः वैदिकः प्रयोगः तत्र एषे इति अत्र उदाहरणम् एषे इति उदाहरणम् इणधातोः पुनः स एव प्रत्ययः तुमर्थे से सेन से इति सूत्रात् से इति प्रत्ययः से प्रत्यये कृते गुणः सार्वधातुकार्धधातुकयोः इति गुणः एकारः इकारस्य एकारः से प्रत्यये परे तदनन्तरम् आदेशप्रत्ययोः एषे एवं वा हरि ओम् आं महोदय आं महोदय आम् अग्रे एषे इति शब्दस्य एषेषु शब्दः कीदृशः वर्तते कृदन्तः एजन्तः अव्ययसंज्ञा भवति एषे इति रूपं को अर्थः गमनम् इत्यर्थः किमर्थः गमनं इणधातोः कः अर्थः इण गतौ इति धातुः गमनम् इत्यस्मिन् अर्थे एषे इति प्रयोगः रथानां गमनम् इत्यस्मिन् अर्थे एषे रथानाम् इति प्रयोगः ऋग्वेदे तादृशः प्रयोगः अयं वैदिकः प्रयोगः छन्दसि एव भवति लोके तथा नास्ति लौकिकः प्रयोगः अयं न अयं तु साक्षात् वैदिकः प्रयोगः एषे रथानाम् अवगतं वा आं महोदय इत्युक्ते कृन्मेदन्तः इति सूत्रं बाहुल्येन वैदिकप्रयोगसाधनार्थं स्वादुमिणमुल् इत्यत्र तु अस्ति लौकिकः प्रयोगः परन्तु अधिकतया तत्र तावत् वैदिकाः शब्दाः साधनीयाः सन्ति सूत्रकारस्य अतः एवं करोति अवगतं वा ये मकारान्ताः तावत् लौकिकाः दृश्यन्ते परन्तु एजन्तः यः अस्ति खलु एजन्तः कृत् तावत् प्रायेण वैदिकविषये विहिताः प्रत्ययाः एजन्ताः तुमर्थे से सेन से इति सूत्रं वर्तते वा तत्र उपरि एकं सूत्रं वर्तते छन्दसि लुङ् लङ् लिटः इति छन्दसि लुङ् लङ् लिटः तस्मात् सूत्रात् छन्दसि इति अनुवर्तते कियत् सूत्रपर्यन्तम् अस्ति इति चेत् तत्र स्त्रिपित्रिदोः कसुन् इति सूत्रपर्यन्तं वर्तते स्त्रिपित्रिदोः कसुन् 17तमं सूत्रं 17 तावत्पर्यन्तं ये प्रत्ययाः विधीयन्ते ते सर्वे छन्दो विषयकाः प्रत्ययाः तेषु एव एते एजन्ताः सन्ति एजन्ताः प्रत्ययाः एकारान्ताः ऐकारान्ताः इति इत्युक्ते कृन्मेजन्तः इति सूत्रं तावत् तत्र तस्मिन् सूत्रे कृन्मेजन्तः इति एतस्मिन् सूत्रे एजन्ताः इति पदम् उपयुक्तं खलु सूत्रकारेण तत् वैदिकशब्दसाधनार्थं कृतं प्रायेण आधिक्यं तावत् वैदिकशब्दानां संसिद्धिः तस्य मुख्यं प्रयोजनम् एषे रथानाम् इति अवगतं वा एषे इति एवं भवति एषणम् इत्यस्मिन् अर्थे एषे इति प्रयोगः तावामेषे रथानाम् इति प्रयोगः अनन्तरं
क्रत्वे दक्षाय जीवसे इति तत्र जीवसे इति प्रयोगः अस्माकं जीवसे इति उदाहरणं तत्र जीवप्राणधारणे इति धातोः असे इति प्रत्ययः अस्मिन्नेव सूत्रे तुमर्थे से सेन् तृतीयः असे इति तुमर्थे से इति एकः प्रत्ययः तदनन्तरं सेन् इति द्वितीयः नकारान्तः अपरः तृतीयः कथम् असे इति असे इति प्रत्ययः अत्र जीवसे इत्यत्र असे इति प्रत्ययः तुमर्थे इत्युक्ते तुमुन् प्रत्ययार्थे इति। तुमुन् प्रत्ययः इत्यर्थः नास्ति अत्र तावत् भावः गृह्यते तुम कर्तुं गच्छति भोक्तुं गच्छति इति तुम् अर्थः तत्र बहुत्र दृष्टः परन्तु सः अर्थः अत्र अभिप्रेतः नास्ति अत्र भावलक्षणः अर्थः भावार्थी भावलक्षणम् इति क्रियान्तरम् अपेक्षिते केवलं तत्र भावः धात्वर्थो भावः इति यः अर्थः अथवा स्वार्थे इत्यर्थः स्वार्थो नाम भावः भावे अर्थे एते प्रत्ययाः भवन्ति जीव इति धातोः असे इति प्रत्यये कृते किं भवति जीव प्लस असे इदानीम् असे इति प्रत्ययः यद्यपि आर्धधातुकसंज्ञकः तथापि जीव इत्यत्र गुणः न भवति जेव इति न भवति कुतः आर्धधातुकसंज्ञकः अस्ति वा असे आम् जीव इत्यत्र उपधायाः स्थाने गुणः कुतो न भवति सूत्रं किम् सार्वधातुकमपि न न न केन सूत्रेण गुणस्य प्राप्तिर्भवति कस्मात् सूत्रात् पुगन्तलघुपटस्य च अत्र किं लघु नास्ति लघु नास्ति ओ ओ क्षम्यताम् लघु नास्ति इति कारणेन अत्र गुणः न भवति जीवसे इति न भवति जीवसे इति अस्ति जीव असे जीवसे जीवसे इदानीम् एजन्तः कृत् तदन्तस्य अव्ययसंज्ञा भवति इति कारणेन जीवसे तस्मात् सुप्रत्ययः तस्य लुग् भवति जीवनम् इत्यस्मिन् अर्थे जीवसे इति रूपम् अवगतं वा आम् अग्रे जोक् च सूर्यन् दृशे अत्र दृशे इति उदाहरणम् अस्माकं दृश् इति धातुः तदनन्तरं केन् प्रत्ययः विधीयते अत्र एकं सूत्रं वर्तते दृशे विख्ये च इति एकादशतमं सूत्रं दृशे विख्ये च लब्धं वा आम् दृशे विख्ये च तस्मात् सूत्रात् दृशे इति निपातनं क्रियते दृशे विख्ये च दृशे इति पदं विख्ये इति पदं च तत्र किं भवति निपात्येते छन्दसे तुमर्थे निपात्येते दिशधातोः तत्र किं निपातनम् इति चेत् केन् इति प्रत्ययः भवति केन् प्रत्ययस्य किम् अवशिष्यते एकारः उपधायाः गुणो न भवति तथैव तिष्ठति दृश्य ए दृशे कृन्मेचन्तः इति अव्ययसंज्ञा अव्ययादाप्सुपः इति सुपः लुक् दृशे अवगतं वा एवं च तत्र क्रत्वे अपि अस्य उदाहरणं वा विख्ये इति उदाहरणं क्रत्वे दक्ष तत्र क्रत्वे दक्षाय क्रत्वे इति नास्ति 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 क्रतवे इति प्रयोक्तव्ये क्रत्वे इति रूपं तत्र सुबन्तमेव तत् जीवसे इत्यत्र अव्ययम् जोक् इत्यस्य अर्थः किं महोदय जोक् पश्येम
ज्योतिः इति वा किमपि अस्ति ओके। वैदिकशब्दः अथवा सः अस्तु, दृश्य इत्यस्य अर्थः दर्शनं वा? दर्शनं दर्शनम् इत्यस्मिन् अर्थे हा? नाम ल्युट् दर्शनं प्रत्यय इव तस्य अर्थः भवति। हा? ल्युडन्त इव दर्शनं हा, जीवनं। दर्शनं गमनं एवं भावः भावार्थ। तस्मिन् अर्थे। हा, अवगतं वा? आम्। एतेषु सर्वेषु अपि उदाहरणेषु अत्र एकारान्तः अस्ति इति कारणेन एजन्तः कृत् तस्मात् अव्ययसंज्ञा अव्ययसंज्ञा भवति, अतः सुब्लुक् एषे जीवसे दृशे वक्षे एतानि उदाहरणानि आम्। अवगतानि वा? आम् महोदय। इदानीम् येन विधिस्तदन्तस्य इति मान्तः कृत् एजन्तः कृत् इति सिद्धः खलु? सूत्रं किमस्ति? कृन्मेजन्तः इति अस्ति। हा? तत्र कृन्मेज् इति उच्यताम्। मेज् कृत् मेज् मश्च एच् च मेज् अथवा मेक् इति। हा? कृन्मेक् इति सूत्रं करोतु इति आक्षेपति सूत्रस्य उपरि। सूत्रकारं पृच्छति कः इति चेत् तत्र येन विधिः तदन्तस्य इति इदानीम् एकारः अथवा एच् प्रत्याहारगतवर्णाः ये सन्ति ते किं भवन्ति? कृत् इत्यस्य विशेषकाः भवन्ति खलु? कीदृशः कृत्? मु कृत् इत्युक्ते मकारान्तः कृत्। म इति एच् इति च कृत् इत्यस्य विशेषणं खलु? इदानीं विशेषणं यत्र भवति अस्मिन् शास्त्रे तस्य विशेषणं कुत्र भवति? विशेषणं तदन्तस्य स्यात् इति खलु नियमः। विशेषणं कुत्र स्यात् इति चेत् तस्य यस्य विशेषणं उच्यते तस्य विशेषस्य अन्तावयवः स्यात् इति नियमः। उदाहरणार्थम् अच् पदम् इति वर्तते इति मन्यामहे। अच् पदं कः अर्थः भवति? इदानीम् अजन्तं पदम् इति वर्तते खलु? सुप् पदं सुबन्तं पदम् इति वदति, एवं खलु? एवं म कृत् इत्युक्ते मकारान्तः कृत्। एवं एच् कृत् इत्युक्ते एजन्तः कृत्। एवं अयम् एजन्तः मकारान्तः कृत् इति कस्मात् भवति? येन विधिस्तदन्तस्य इति सूत्रादेव भवति खलु? एवं येन विधिस्तदन्तस्य इति सूत्रादेव एजन्तः कृत् मकारान्तः कृत् इति सिद्धे सूत्रे किमर्थं कृन्मेजन्तः इति अन्तः ग्रहणं करोति? अवगतं वा? आम्। प्रष्टुः आशयः अवगतो वा? आम् आम्। येन विधिस्तदन्तस्य इति नियमादेव मान्तः कृत् एजन्तः कृत् इति तदन्तविधिः सिद्ध्यति। एवं सिद्धे पुनः सूत्रे कृन्मेजन्तः इत्यत्र अन्तग्रहणं किमर्थं करोति? अन्तग्रहणं किमर्थं? येन विधिस्तदन्तस्य इति मान्तः कृत् एजन्तः कृत् इति सिद्धे अन्तग्रहणं किमर्थम् इति चेत् अन्तग्रहणम् औपदेशिकप्रतिपत्त्यर्थम्। उपदेशे ये एजन्ताः भवेयुः, उपदेशे एव मकारान्ताः भवेयुः, तेषां ग्रहणं कर्तव्यम्। इत्युक्ते अनुबन्धकार्येषु सम्पन्नेषु सत्सु उपदेशे यः एजन्तः तस्य ग्रहणं कर्तव्यम्। उपदेशे एव यः मकारान्तः तस्यैव ग्रहणं कर्तव्यम्। इह मा भूत् कुत्र? आधये चिकीर्षवे कुम्भकारेभ्यः। अत्र इदं सूत्रं न प्रवर्तेत इत्येवम् अर्थम् अत्र अन्तग्रहणं कृतं। तेन अन्तग्रहणस्य किं प्रयोजनम्? उपदेशे एव एकारान्तः स्यात्, उपदेशे एव एजन्तः स्यात्। इदानीम् आधये इति पश्यामः। इह महाभूत् इति उक्तम्। आधये
इति प्रयोगः। आधये इति आङ् उपसर्गपूर्वकात् दधाति धा इति धातोः दुधाय् धारणपोषणयोः धा इति धातोः की इति प्रत्ययः भवति उपसर्गे घोः किः इति सूत्रात्। घुसंज्ञकेभ्यः उपसर्गे उपपदे की इति प्रत्ययः भवति। आङ् इति उपसर्गः, घुसंज्ञकः धा इति धातुः, दाधा घुदा खलु। घुसंज्ञकः धा इति धातुः, तस्मात् की इति प्रत्ययः भवति। तदनन्तरं किं भवति? आ धकारोत्तरः आकारः अस्ति खलु, ध प्लस् आ धा, सः आकारः लुप्यते कदा? अदा केन सूत्रात्? केन सूत्रेण इति चेत् आतो लोप इति च इति सूत्रम्। आकारान्तस्य अङ्गस्य लोपः भवति इडादौ किति, इडादौ प्रत्यये परे एवं कित् प्रत्यये परे च। अयं कित् प्रत्ययः अस्ति वा? की। अयं की प्रत्ययः कित् अस्ति, तस्मिन् परतः किं भवति? आकारस्य लोपः भवति। कितिङ् इति उक्तम्, अतः किति प्रत्यये परतः आकारस्य लोपः भवति। आध् इ आधि, तस्मात् कृदन्तात् एक चतुर्थी एकवचनं ङे अस्ति वा? एवम् आधि प्लस् ङे। इदानीं ङे प्रत्यये परे आधि इति इकारान्तस्य शेषोऽभ्यसखि इति सूत्रेण घिसंज्ञा वर्तते वा? अस्ति वा? घी इति संज्ञा आधि इत्यस्य। तस्य चतुर्थी विभक्तौ किं भवति? घेः ङिति, घेर्ङिति इति सूत्रम्। ङित् प्रत्ययेषु परतः घिसंज्ञकस्य अङ्गस्य किं भवति? गुणो भवति। एवं वा? इदानीम् आधे इति रूपम्। इदानीम् आधे इत्यत्र योऽयम् एकारः वर्तते, सः कस्य एकारः? प्रत्ययस्य एकारः। इ इत्यस्य इदानीम् इकारः आसीत् खलु, कृत् प्रत्ययः इकारः, की प्रत्ययस्य इकारः, स एव इकारः इदानीम् एकाररूपेण जातः वर्तते। अयम् एकारः कृत् प्रत्ययश्च, एवं वा? इदानीम् एजन्तः कृत् इति वक्तुं शक्यते वा आधे इत्यस्य? वक्तुं शक्यते किल। एजन्तः अस्ति, कृत्संज्ञकः अस्ति, अतः कृदन्तः। कृदन्तः यः एजन्तः, तस्य किं भवति? अव्ययसंज्ञा भवति। अव्ययसंज्ञायां सत्यां किं भवति? चतुर्थी विभक्तेः अत्र एकारस्य लोपः स्यात् खलु। इदानीम् अन्तग्रहणं पुनः कृतं। किमर्थम्? उपदेशे एव एजन्तः स्यात्। अयं कृत्प्रत्ययः उपदेशे एजन्तः स्यात्। उपदेशे कीदृशः अस्ति? कृत् इति अस्ति, इकारान्तः अस्ति, एजन्तः अस्ति वा? इदानीम् अनुबन्धकार्येषु सम्पन्नेषु अयं कृत्प्रत्ययः कीदृशः इति चेत् अनेजन्तः। तत्रापि तथा एव आसीत् किल महोदय, उपदेशे एजन्तः नासीत् किल। से इत्यत्र कः अन्ते कः वर्तते? से इत्यत्र एकारः अस्ति। असे इत्यत्र कः? एकारः। दृशे इत्यत्र केन् प्रत्ययः। उपदेशे अनुबन्धकार्येषु सम्पन्नेषु केन् प्रत्ययस्य किम् अवशिष्यते? एक एव। उपदेशे एव एजन्तः वर्तते, परन्तु अत्र उपदेशे एजन्तः अस्ति वा? नास्ति। अङ्गकार्यं भवति, विभक्तौ परतः इकारस्य गुणः गुणो जायते। तत्र आधे इति रूपं यदा भवति तदा इदानीम् एजन्तः खलु। उपदेशे एजन्तः नास्ति। अन्तग्रहणं किमर्थं कृतम् इति चेत् उपदेशे एव एजन्तः यथा स्यात् औपदेशिकप्रतिपत्त्यर्थम् इत्युक्तम्। उपदेशे एव एजन्तः यदा भवति तदा एव तत् सूत्रं कृन्नेजन्तः इति सूत्रं प्रवर्तते। अत्र उपदेशे एजन्तः नास्ति। चतुर्थी ङित् प्रत्यये परतः
इकारस्य गुणो भवति तदनन्तरम् एजन्तः कृत् अतः अत्र कृन्मेजन्तः इति सूत्रं न प्रवर्तते अत्र एजन्तः कृत् इति अव्ययत्वे किं जायेत सुप्लोपः जायेत आधे इत्येव रूपं स्यात् किम् इष्यते आधये एकारस्य अयादेशः आधै ए आधये इति रूपम् आधये इति रूपम् इष्यते परन्तु आधे इति रूपं प्राप्नोति यदि अत्र कृन्मेजन्तः इत्यत्र अन्तग्रहणं पुनः न पठितं स्यात् यदि अन्तशब्दस्य पुनः पाठः न क्रियते तर्हि औपदेशकप्रतिपत्तिः न स्यात् उपदेशे एव एजन्तः इति नियमः न भवति यदा कृत्प्रत्ययः एकारान्तः भवति अथवा एकाररूपः यः कृत् तदन्तस्य अव्ययसंज्ञा भवति इति नियमः तदा अत्र दोषः स्यात् अवगतं वा एवमेव चिकीर्षवे कर्तुम् इच्छति इति चिकीर्षुः यः कर्तुम् इच्छति सः चिकीर्षुः भवति खलु कृ धातोः सन्नन्तात् उ प्रत्ययः सनाशंस भिक्ष उः इति सूत्रं सनन्तात् किं भवति उ इति प्रत्ययः भवति चिकीर्षु इति रूपं तस्य कृ धातोः सन् प्रत्ययः सन् प्रत्यये परे सर्वम् अभ्यासकार्याणि सर्वाणि भवन्ति तदनन्तरं चिकीर्षु इति उकारान्तम् उ प्रत्ययान्तं रूपम् इदानीं चिकीर्षु इति पदात् इति शब्दात् ङे इति प्रत्ययः अत्रापि घेर्ङिति इति गुणः प्राप्नोति किं भवति चिकीर्षो इति भवति एवं वा चिकीर्षो इति भवति इदानीं पुनः एजन्तः कृत् इति वक्तुं शक्यते वा अयम् उ प्रत्ययः कृत् प्रत्ययः सनाशंस भिक्ष उः इति सूत्रं तावत् कृतधिकारे विहितः सनाशंस भिक्ष उः इति सूत्रं कुत्र वर्तते एकवारं पश्यन्तु तृतीयाध्यायस्य द्वितीये पादे वर्तते तत् सूत्रं 168 अथवा 169 समथिंग 168 सनाशंस भिक्ष उः इति सन् आशंस अन्यत् भिक्ष इति एतेभ्यः किं भवति उ इति प्रत्ययः भवति आशंसुः भिक्षुः भिक्षुः इति पदं श्रुतं स्यात् खलु अयं भिक्षुः वर्तते भिक्षणं शीलम् अस्य इत्यस्मिन् अर्थे ताच्छीलः ताच्छीलादिषु अर्थेषु उ इति प्रत्ययः भवति कर्तुम् इच्छा शीलमस्य इति चिकीर्षुः अयम् उ प्रत्ययः कृत् वर्तते इदानीं ङित् प्रत्यये परतः तस्य गुणः भवति घेर्ङिति इति तदनन्तरम् इदानीं कृदन्तः एजन्तश्च इति कृत्वा अत्र कृन्मेजन्तः इति सूत्रं प्रवर्तेत तद्बाधनार्थं पुनः औपदेशिक अन्तग्रहणं कृतम् औपदेशिकप्रतिपत्त्यर्थम् अन्तग्रहणं पुनः कृतं तेन उपदेशे यः एजन्तः तत्रैव इदं सूत्रं प्रवर्तते अयं कृत् प्रत्ययः उपदेशे एजन्तः नास्ति अयं प्रत्ययः उ इति अनेजन्तः वर्तते यः गुणे जाते एजन्तः भवति गुणात् पूर्वम् अनेजन्तः अवगतं वा अत्रापि यदि अव्ययत्वं स्यात् तदा सुब्लोपः चिकीर्षो इत्येव रूपं किम् इष्यते चिकीर्षवे इति रूपम् इष्यते चिकीर्षो इति ओकारस्य अबादेशः चिकीर्षव ए चिकीर्षवे इति रूपम् इष्यते किं जायते चिकीर्षो इति रूपं जायते एवं कुम्भकारेभ्यः इदं प्रसिद्धम् उदाहरणं कुम्भकारेभ्यः इति कुम्भं करोति इति कुम्भकारः तेभ्यः कुम्भकारेभ्यः कुम्भकारशब्दात् भ्यस् चतुर्थी बहुवचनम् अथवा पंचमी बहुवचनं तदनन्तरं किं भवति बहुवचने जल्येत् अकारस्य एकारादेशः इदानीं कुम्भकारः इत्यत्र कः प्रत्ययः कुम्भकारः
कुंभं करोति इति कुंभकारः। कः प्रत्ययः अत्र? घय अण् प्रत्ययः। ओ कर्मणि अण् कर्मण्यण् अण् प्रत्ययः। अयम् अण् प्रत्ययः कृत् अस्ति वा न वा? आम् परन्तु उपदेशे एजन्तः अस्ति वा? अण् प्रत्ययः न नास्ति। बहुवचने झल्येत् इति यदा एकारः जायते तस्य तदा अयम् अण् प्रत्ययः एकारः अस्ति वा? स एव अकारः इदानीम् एकाररूपेण जातः। इदानीम् एजन्तः कृत् इति वक्तुं शक्यते वा? न न वक्तुं शक्यते खलु? शक्यते किन्तु उपदेशे नास्ति। उपदेशे नास्ति, परन्तु इदानीम् अयं कृत् अकारः पूर्वम् आसीत्, इदानीम् एकारं सम्पन्नः, एकारः सम्पन्नः खलु? एकारापन्नः इदानीम् अकारः। इदानीम् एकारः अस्ति, बहुवचने झल्येत् इति एकारे कृते अकारः, अकारस्य स्थाने एकारादेशः जायते। स एव अकारः स्थानिवद्भावेन, स एव कृत् स्थानिवद्भावेन एकारः कृत् अस्ति। कुम्भकारे इति एजन्तः कृत् इति कृत्वा अत्रापि प्राप्नोति। यदि अन्तग्रहणं न करोति सूत्रकारः, कृन्मेजन्तः इत्यत्र अन्तग्रहणं न करोति चेत् तत्र अत्रापि प्राप्नोति इदं सूत्रम्। अरे इदानीम् एकारान्तः कृत् वर्तते, एजन्तः कृत् इति कृत्वा अव्ययसंज्ञां शास्ति। अव्ययसंज्ञायां सत्यां किं स्यात्? भ्यस् इत्यस्य लोपः स्यात्। कुम्भकारे इत्येव स्यात् रूपम्, अव्ययादाप्सुपः इति खलु? अतः तद् वारणार्थं पुनः अन्तग्रहणं कृतम्। इत्युक्ते उपदेशे एव एकारान्तः स्यात्, उपदेशे एव एजन्तः स्यात्, उपदेशे एव मकारान्तः स्यात्। अवगतं वा? आं महोदय। अत्र एजन्तः कृत् इति अव्ययत्वे सुब्लोपः स्यात्। एवं च कृन्मेजन्तः इदं सूत्रमपि सम्पन्नम्। कृन्मेजन्तः कृद्यो मकारान्तः एजन्तश्च तदन्तं शब्दरूपम् अव्ययसंज्ञं भवति। एतानि उदाहरणानि प्रत्युदाहरणानि अन्तग्रहणस्य इदं प्रयोजनम्। अवगतं वा? आम्। अत्र समापयामः। अग्रिमकक्षा बुधवासरे भविष्यति।